भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ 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 भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ
भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे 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 भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्।
विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय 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 विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्।
विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय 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 विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्।
भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे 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 भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्।
विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय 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 विद्महे भवपुत्राय धीमहि
तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ
भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः
तन्नशास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता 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 प्रचोदयात्। ॐ भूतनाथाय विद्महे
भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्।
विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्। ॐ भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्ता प्रचोदयात्।